गुरुभ्यो नमो नमः। ब्रिगेडियर विद्याधर संस्कृत विद्यालय भुवनेश्वरीतः अहं शिवं बलूनी पूर्वमध्यमा प्रथम वर्षस्य छात्रोऽस्मि। अस्यां वाद विवाद प्रतियोगितायां विद्यालयेषु संस्कृतमाध्यमेन संस्कृत शिक्षणम् आवश्यकम् इति विषयम् अधिकृत्य वादपक्षतः स्वविचारान् प्रस्तावयामि। भाषा से भवन्तः ध्यानेन श्रोष्यन्तु। संस्कृतं केवलं भाषा न अपितु भारतीय संस्कृते जीवनधारा, ज्ञानस्य भण्डारः, चरित्र निर्माणस्य आधारः च अस्ति। प्राचीन कालात् आरभ्य वेदाः, उपनिषदः, स्मृतयः, काव्यानि, शास्त्राणि च संस्कृते एव रचितानि। एषा भाषा न केवलं शब्दार्थज्ञानं ददाति अपितु जीवनदर्शनं, तर्कशक्तिं, नैतिकबोधं च बालकेषु सञ्चारयति। यदि विद्यालयेषु संस्कृतमाध्यमेन शिक्षणं क्रियते तर्हि छात्रस्य उच्चारणशुद्धिः, शब्दसम्पन्नता, वाक्यरचनासु प्रावीण्यं च लघुश्रमेण एव प्राप्तुं शक्यते। संस्कृत व्याकरणस्य सूक्ष्मता, पाणिन्याः नियमावलिः, तर्कपरम्परा च बालकस्य मस्तिष्के तार्किक समुचित विचारस्य विकासं निश्चितं भविष्यति। अतः निश्चयेन वक्तुं शक्यते यत् विद्यालयेषु संस्कृतमाध्यमेन शिक्षणम् आवश्यकम्। महिमान्याः संस्कृतकाव्ये न केवलं शब्दसौन्दर्यम् अपितु जीवनोपदेश, नैतिकता, धर्मबोधः च स्फुटं दृष्टः। भगवद्गीतायाम् उक्तं सा विद्या या विमुक्तये या विद्या मोक्षप्राप्तये सहायकत्वेन कारिणी। विद्यालयेषु संस्कृतमाध्यमेन शिक्षणं बालिकानां ज्ञानं केवलं बौद्धिकतया न परन्तु चरित्रगुणनिर्माणेन च सम्पादयति। अतः सुस्पष्टमस्ति यत् संस्कृतमाध्यमेन शिक्षणम् आवश्यकं वर्तते। यथार्थतः संस्कृतं तु आधुनिकविज्ञानस्य, गणितस्य, तर्कशास्त्रस्य, आयुर्वेदस्य च गूढेषु ग्रन्थेषु दिव्यमाणिक्यवत् सूक्ष्मतया गुम्फितमस्ति। यदि बालकाः संस्कृतमाध्यमेन संस्कृताः भवन्ति तर्हि तेन केवलम् अमूल्यं प्राचीनज्ञानं साधिकारं करिष्यन्ति अपितु तस्याः भाषायाः तार्किकसंरचनया प्रेरिताः सन्तः आधुनिकविज्ञानस्य विषयेऽपि गहनतया चिन्तनं साधयितुं समर्थाः भविष्यन्ति। अनेन कारणेन निसन्देहं घोषयितुं शक्यते यत् राष्ट्रस्य बौद्धिक पुनर्जागरणाय संस्कृतमाध्यमेन शिक्षणम् अधुना अनिवार्यमस्ति। वर्तमान कालस्य विरोधिनः एतत् तर्कं प्रस्तौति यत् युगस्य आवश्यकतानुसारं वर्तमाने छात्राणां केवलं रोजगारक्षमता, प्रत्यक्ष व्यवहारिक ज्ञानं च अधिकम् आवश्यकम्। तत्र अहं दृढतया प्रत्युत्तरं ददामि। संस्कृत माध्यमेन शिक्षणं केवलं काचित् प्राचीन भाषा दीक्षा न अपितु मेधां तीक्ष्णीकर्तुं, तार्किक बुद्धिं, गभीरं सांस्कृतिक बोधं, उत्कृष्टं संवादकौशलं च बलवती कर्तुं परमं साधनमस्ति। यदि बालकः संस्कृत ग्रन्थानां गहनं तत्त्वज्ञानम् आत्मसात् करोति तर्हि सः न केवलं संस्कृतज्ञः कोशगतः भविष्यति अपितु सजीवः, संस्कृतप्रियः, सभ्यनागरिकः च भविष्यति। अनेन प्रमाणेन सुस्पष्टमस्ति यत् व्यक्तित्वस्य सर्वाङ्गीण विकासार्थं संस्कृतमाध्यमेन शिक्षणम् अपरिहार्यं वर्तते। विद्यालयेषु संस्कृतमाध्यमेन शिक्षणं बालकस्य मानसिकक्षमतां, स्मरणशक्तिं, एकाग्रता, संयमं च अद्भुतरूपेण वर्धयति। यदा बालकः व्याकरणस्य, छन्दसः, अलङ्कारस्य च सूक्ष्मतत्त्वेषु गम्भीरतया चिन्तयति तदा तस्य मस्तिष्के तार्किक शक्ति, शब्द संयोजन कला, सौन्दर्यबोधः च अचलायमान रूपेण स्थाप्यते। संस्कृत माध्यमेन शिक्षणस्य सामाजिकं योगदानमपि महान् अस्ति। संस्कृतज्ञः व्यक्ति परम्परा ग्रन्थानाम् अनुवादे, मौलिक अनुसन्धाने, नूतन शोधे च राष्ट्रस्य मानम् उच्चैः वर्धयति। यदि बालकः शैशवादेव संस्कृत माध्यमेन सुशिक्ष्यते तर्हि सः न केवलं भाषा विद्यया अपितु अस्माकम् अमूल्यं संस्कृते संस्काराः, कौशलेन च परिपूर्णाः भविष्यन्ति। अतः सारांशरूपेण एतत् सिद्धं भवति यत् समग्र राष्ट्रोत्थानाय संस्कृत माध्यमेन शिक्षणम् अत्यावश्यकम् अस्ति। यदि विरोधिनः एतत् आक्षेपं कुर्वन्ति बालकाः प्रारम्भे संस्कृतस्य क्लिष्टत्वेन प्रभाविताः स्युः तर्हि अस्माकं समाधानमस्ति यत् प्रारम्भे द्विभाषीय पद्धति निश्चितम् अधिकम् अनुकूलः। तथापि संस्कृतमाध्यमं सदा समग्रस्य पाठ्यक्रमस्य दृढः मूलाधारः भविष्यति। अर्थात् प्रारम्भे मातृभाषा आधारितं शिक्षणं सादरं स्वीकृतं परन्तु शीघ्रमेव संस्कृतमाध्यमेन संस्कृत ग्रन्थानां प्रत्यक्ष पाठनम् अपरिहार्यमस्ति। अतः अस्मिन् विषये न कोऽपि संशयः यत् विद्यालयेषु संस्कृतमाध्यमेन शिक्षणम् अत्यन्तम् आवश्यकम् आसीत्, अस्ति, भविष्यति इति। धन्यवादः।
ब्रिगेडियर विद्याधर जुयाल संस्कृत विद्यालय भुवनेश्वरितः अहम् अमित गोदयालः पूर्व मध्यम द्वितीय वर्षस्य छात्रोऽस्मि। अस्यां वाद विवाद प्रतियोगितायां विद्यालयेषु संस्कृत माध्यमेन संस्कृत शिक्षणम् आवश्यकम् इति विषये विवाद पक्षतः स्वविचारान् प्रस्तौमि। आशा से भवन्तः ध्यानेन श्रोष्यन्ति। अयि मान्याः संस्कृत भाषा निश्चयेन अस्माकं प्राचीन परम्परायाः गौरवम् अस्ति, किन्तु अद्यतन काले शिक्षणस्य क्षेत्रे तस्याः माध्यमत्वं सर्वथा उचितं न भवति। संस्कृतम् अद्य व्यवहारभाषा नास्ति। विद्यालयेषु यत्र विज्ञानं, गणितं, संगणक विज्ञानम्, अर्थशास्त्रं च अध्याप्यते, तत्र संस्कृत भाषायाः नूतन पारिभाषिक शब्दाः अल्पा एव सन्ति, येन छात्राः तेषां विषयाणां गूढार्थं सुगमेन न बोधयितुं शक्नुवन्ति। अतः विद्यालयेषु संस्कृत माध्यमेन अध्ययनम् आवश्यकं नास्ति। संस्कृत माध्यमेन शिक्षयितुं योग्याः शिक्षकाः न्यूनाः सन्ति। यदि शिक्षकः स्वयं विषयं संस्कृतेन अध्यापयितुम् असमर्थः तर्हि शिक्षणं केवलं नामात्रम् एव भवति। अतः विद्यालयेषु संस्कृत माध्यमेन शिक्षणम् आवश्यकम् इति सर्वथा निराधारः। संस्कृत भाषा आरम्भे बालकानां कृते कठिनत्वेन अनुभूयते। यदि प्रारम्भे एव कठिन भाषायां शिक्षणं दीयते तर्हि छात्रेषु अध्ययनस्य प्रति रुचिह्रासं प्राप्नोति। अतः गदितुं शक्यते यत् संस्कृत माध्यमेन शिक्षणम् आवश्यकमिति असत्यम्। इदानीमेव मम मित्रेण शिवमेन उक्तं यत् संस्कृत माध्यमेन शिक्षणं बालकस्य मानसिक क्षमतां, स्मरण शक्तिं, एकाग्रतां, संयमं च अद्भुत रूपेण वर्धयति। परञ्च मित्र, आधुनिककाले शिक्षणस्य उद्देश्यः केवलम् एवमेव नास्ति, अपितु रोजगार प्राप्तिः, वैज्ञानिक चिन्तनं, प्रयुक्ति कौशलं च। एतानि कौशलानि संस्कृत माध्यमेन न अपितु आङ्ग्ल अथवा मातृभाषा माध्यमेन शिक्षायाम् अधिकं विकसितानि दृश्यन्ते। अतः संस्कृत माध्यमेन शिक्षणम् आवश्यकम् इति सत्यं न प्रतीयते। इदानीमेव वादपक्षतः भवद्भिः श्रुतं यत् संस्कृत माध्यमेन शिक्षणम् आवश्यकम्, परञ्च यदि सम्पूर्णं शिक्षणं संस्कृत माध्यमेन क्रियते तर्हि छात्राः समाजे, राष्ट्रव्यवहारे, वैश्विक प्रतिस्पर्धायां च पृष्ठे एव पतन्ति, एवं तेषाम् उच्चशिक्षायाः अवसराः अपि न्यूनाः भवन्ति। एतदर्थं संस्कृत माध्यमेन शिक्षणम् आवश्यकम् इति समीचीनं नास्ति। संस्कृत माध्यमेन शिक्षणं सांस्कृतिक ज्ञानं ददाति, किन्तु तस्य व्यावहारिक प्रयोजनं सीमितमेव अस्ति। विज्ञान प्रयोगशालायां, औद्योगिके, चिकित्सायां वा संस्कृत भाषायाः प्रत्यक्षोपयोगः विरलः अस्ति। अतः संस्कृत माध्यमेन शिक्षणम् आवश्यकमिति सुष्ठुः न प्रतीयते। सद्यैव अस्माभिः श्रुतं यत् संस्कृतं नीतिशिक्षायाः, संस्कृतिज्ञानस्य, चरित्र निर्माणस्य च साधनम् अस्ति, किन्तु अहं वक्तुम् इच्छामि यत् शिक्षणस्य मुख्य माध्यमरूपेण तस्य उपयोगः यथार्थः न भवति। संस्कृतस्य रक्षणं शिक्षणस्य माध्यमेन न अपितु तस्य अध्ययनम्, अनुवादकार्यं तथा अन्यभाषा सहयोगेन सम्भवति। अतः विद्यालयेषु संस्कृत माध्यमेन शिक्षणम् आवश्यकम् इति मतं व्यवहारतः न स्वीकर्तव्यम्। एतदर्थं विद्यालयेषु संस्कृत माध्यमेन शिक्षणम् आवश्यकं न आसीत्, नास्ति, न भविष्यति इति। धन्यवादः।